नमस्ते नमस्कार। महोदय। स्वार्तावल्याः त्रिज्याप्रभागे भवतां स्वागतमस्तु। अनुगृहीतोऽस्मि। भवान् संस्कृताश्रित अध्ययनदृशा लालबहादुर शास्त्री राष्ट्रीयसंस्कृतविद्यापीठे अधीतवान्। आम्। तर्हि गुरुकुलीयोऽस्ति तत्र परिसरः परिवेशो वा आधुनिकयुवप्रजानां कृते आधुनिकशिक्षणपद्धत्या सह अपि वा गुरुकुलीयपरिवेशस्य आवश्यकता वर्तते? संस्कृत अध्ययन अध्यापन परंपरायां या अस्माकं परंपरागत पद्धतिः वर्तते सा तु सातत्यपूर्णा। परंपरा स्पर्शं विना शास्त्राणां ज्ञानं भवितुं नार्हति। अतः गुरुकुलीयपद्धत्याः या विशेषताः सा न उपेक्षणीया। तर्हि सामञ्जस्यं कथं भवेत्? यदि शास्त्राणां ज्ञानं सम्यक् रूपेण गुरुकुलपद्धत्या भवति, तदनन्तरम् आधुनिकपद्धत्या यत् किञ्चिदपि अध्यापनं वा अस्माभिः क्रियते, तत्र तस्य वैशिष्ट्यं स्वयमेव स्फुटीभवति। भवान् तु दर्शनशास्त्रप्रवीणः। दर्शनशास्त्रमेव अध्येतुं भवान् जापानदेशमपि गत्वा तत्र टोकियो विश्वविद्यालये अध्यापनकार्यं कृतवान्। तत्र जापानीया संस्कृतिः या वर्तते तस्याम् उत वा तत्रत्य बौद्धसंस्कृतौ भारतीय जीवनसरण्याः उत वा भारतीयदेवादिकानामपि गहनप्रभावो परिदृश्यते। तद्विषये किमस्ति भवताम् अभिमतम्? अत्र द्रष्टव्यं 5,000 वर्षेभ्यः भारतीय संस्कृति परंपरा विश्वस्य भिन्नेषु भागेषु प्रवाहिता वर्तते। बौद्ध संस्कृति माध्यमेन अस्माकं संस्कृत परंपरा तत्र गता। तत्र क्योतो विश्वविद्यालये, टोकियो विश्वविद्यालये च अन्येषु विश्वविद्यालयेषु अपि संस्कृतस्य अध्ययनं विशेषतः भारतीय दर्शनानां बौद्धदर्शनस्य च विशेषतः अध्ययनं भवति। यथा सूचितं भवत्या यत् तत्र देवशास्त्रमपि भारतीयपरम्परायाः किञ्चित् परिवर्धितं देवशास्त्ररूपेण तत्र विराजते। एवं तत्र सुदीर्घपरम्परा वर्तते भारतीयदर्शनस्य, भारतीयसंस्कृतेः अध्ययनस्य, अध्यापनस्य वा। उदाहरणार्थं टोकियो विश्वविद्यालयस्य प्रोफेसर् उई महोदयेन चीनी भाषायाम् उपलब्धम् आसीत् वैशेषिकशास्त्रपरकं किञ्चित्, तस्य उद्धारः कृतः उई महोदयेन। तदनन्तरं मम परमगुरुपादैः हाजिमे नाकामुरा महोदयैः वेदान्तशास्त्रस्य, विशेषतः अद्वैतवेदान्तशास्त्रस्य अध्ययनपरम्परा तत्र सञ्चालिता। मम गुरुणः आचार्य सेंगाकु मायदा महोदयेन शंकराचार्यरचित उपदेशसहस्र्याः समालोचनात्मकं संस्करणं प्रदत्तं संस्कृत जगति। अतः तत्र समृद्धा परंपरा वर्तते भारतीय संस्कृतेः अध्ययनस्य, अध्यापनस्य च। तर्हि आधुनिकसन्दर्भे यदि वयं पश्यामः, संस्कृतविषये युवप्रजानां काचिदस्ति उपेक्षावृत्तिः उत वा अरुचिः। यतोहि नैषा भाषा आजीविकोपयोग्या, अस्याः अध्ययनेन आजीविकोपार्जनाय न सन्ति बहवः अवसरः। एतद्विषये किमस्ति अभिमतं भवतां? सर्वप्रथमं विचारणीयं किं नाम संस्कृतं। संस्कृतं नाम भारतस्य आत्मतत्त्वं, भारतस्य स्थितिः, भारतस्य आधारः संस्कृतं। यदि संस्कृतस्य उपेक्षा भवति
अर्थात अत्र राष्ट्रद्रोहः भवति। एवं राष्ट्रद्रोहः। राष्ट्रद्रोहः अस्माकं स्थितिः नास्ति संस्कृतं विना किमधिकम्। अस्माकं समाजस्य या वर्तते जागृत अवस्था संजीवनी संस्कृतसाहित्यं संस्कृतपरम्परा वर्तते। आधुनिके काले यदि संस्कृतं नास्ति तर्हि सर्वाः भारतीयभाषापि स्थितुं न समर्थाः, तासाम् अवस्थितिः अशक्या। अशक्याः। परं आधुनिके व्यावहारिके जगति तु सर्वे अर्थार्जनमेव प्रमुखम् अस्ति, जीवितस्य उपयोजनं। न मया दृष्टं मम जीवने कदापि यः कोऽपि संस्कृतस्य सेवां करोति, संस्कृतस्य सम्यक् ज्ञानं प्राप्नोति, स धनहीनः। नास्ति एतादृशी अवस्था, नास्ति। ये केऽपि सन्ति विद्वांसः, विद्यायाः प्रयोजनम् आजीविका नास्ति। विद्यायाः प्रयोजनं वर्तते यत् संस्कारितः मानवः भवेत्। यदा वयं संस्कारितः तदा आजीविकायाः ये प्रश्नाः तेषां समाधानं स्वयमेव भवति। सत्यमेतत्। अस्माभिः दृष्टम् अत्र सहस्राधिकछात्राः अत्र अस्माकं विभागे पठन्ति, MA PhD उपाधि कृते संलग्नाः सन्ति। न कोऽपि आजीविका विहीनः। विद्यालये महाविद्यालये तत्र IAS परीक्षायां तत्र डिफेन्स् सेवायां सर्वे अवसराः प्राप्नुवन्ति। अर्थात सर्वेषु क्षेत्रेषु संस्कृताध्यायीनां गतिः शक्या वर्तते। साम्प्रतिकं हि वर्षं जगति सर्वत्र महात्मगान्धिनः सार्धैकशततमजयन्तीवर्षत्वेन आमान्यते। भवान् तावत् गान्धिवादिविचाराणाम् अग्रणी पुरस्कर्ता ख्यातनामोऽस्ति एतद्विषये। तर्हि महात्मगान्धिविषये संस्कृतसाहित्ये अपि किमपि अपूर्वं कार्यं जातमस्ति? यदा गान्धी कथयति स्वराज इति शब्दः, तर्हि गान्धी कथयति स्वराज शब्दोऽयं वेदस्य शब्दः। यो अर्थः ऋग्वेदे स्वराज विषये वर्तते सैव अर्थः अत्र प्रयोजनीयः। चारुदेवशास्त्रिणः सर्वप्रथमं गान्धीकाव्यं लिखितम्। अत्र पुण्यपतने क्षमाराव, सत्याग्रह गीता, गांधी गीता। संस्कृत साहित्ये तु गान्धीम् आश्रित्य न केवलं नाटकानि, काव्यानि, लघुकाव्यानि, विपुलसाहित्यं विरचितं। यतोहि संस्कृतज्ञेभ्यः सरलम् इदं ज्ञातुं यत् अयमेव मानवः महात्मारूपेण भारतीयसंस्कृतेः प्रतिष्ठापकः। अतः गान्धी स्मरणे, गान्धी स्तुतौ भारतीय चिन्तनस्य स्तुतिः भवति। इदमेव कारणं। महान् एषः विचारः। अस्तु, भवता सह एषः संवादः अतीव रुचिरः सम्पन्नः। वार्तावलीपक्षतः भवत्कृते साधुवादान् व्याहरामि, हार्दान् साधुवादान् व्याहरामि। अनुगृहीतोऽस्मि। धन्यवादाः।